ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे स्मः। तद्धितेष्वपि तत्र अपत्यादिविकारान्तार्थसाधारणप्रत्ययाः इति प्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्र गतपाठे अस्माभिः गतपाठः प्रथमः पाठः अस्य प्रकरणस्य प्रवृत्तः। तस्मिन् पाठे अस्माभिः समर्थानां प्रथमाद्वा इति तत्र सूत्रं पठितं। नाम तत्र तद्धिते विशिष्य कश्चन अधिकारविशेषः एषः, अधिकारः अयं, नाम अधिकारसूत्रमिदं तत्र प्राग्दिशो विभक्तिः इति सूत्रात् पूर्वं अस्य क्षेत्रं भवति, अस्य अधिकारस्य। तत्र च तद्धितसम्बद्धाः केचन नियमाः अस्माभिः अत्र पठिताः। समर्थानाम् इत्यत्र बहुवचनत्वं कुतः इत्यत्रापि कश्चन विचारः अस्माभिः श्रुतः। तत्र केचन बहुवचनबलात् अनेकसमर्थसमवायस्य समवाये एव अस्य प्रवृत्तिः भवति। एवञ्च प्राग्दिशः इत्यादिषु स्वार्थिकप्रत्ययविधिषु नास्य प्रवृत्तिः इति लभ्यते इत्याहुः। तदनन्तरम् अस्माभिः अत्र सामर्थ्यं नाम किं, सामर्थ्यम् इत्यनेन किं विवक्षितम् इति पठ्यमानं वर्तते। यद्यपि समर्थः पदविधिः इत्यत्रापि सामर्थ्यम् उक्तमेव, तर्हि एकार्थिभावः यथा समस्तपदेषु लभ्यते तद्वद् तद्धितपदेषु अपि लभ्यते इति कृत्वा समर्थः पदविधिः इत्यनेनैव अत्र सामर्थ्यस्य निर्वाहः भवति इति कृत्वा समर्थानां प्रथमाद्वा इत्यत्र समर्थानाम् इत्यस्य वचनस्य किं प्रयोजनं तदस्माभिः चिन्त्यमानं वर्तते। किञ्च गतपाठे विशेषेण प्रथमात् इत्यनेन किं ग्राह्यं, नाम प्रथमं पदं, प्रथमः शब्दः कः तद्विषये अपि अस्माभिः दृष्टं यत् तस्यापत्यमिति षष्ठ्यन्तेन तद्धितस्य विग्रहे यत् षष्ठ्यन्तं निर्दिष्टं भवति तदेव अत्र प्रथमं पदं भवति, तस्मादेव च प्रत्ययः भवति इति वासुदेवः इत्यादीन् प्रयोगान् आदाय अस्माभिः गतपाठे तत्र चर्चाः कृताः। अस्तु, इदानीं सामर्थ्यविषये अस्माभिः चिन्तनीयं वर्तते। तत्र एकेन उदाहरणेन अस्माभिः अयं विचारः अवगन्तुम् आरब्धः वर्तते। सामर्थ्यम् इत्यस्य तत्र निर्वचनं कृतं परिनिष्ठितत्वम् इत्यस्यापि तत्र स्पष्टतया उक्तं कृतसन्धिकार्यत्वम् इति। तत्र उदाहरणम् अस्माभिः आरब्धमासीत् सौत्थितिः। तदेव उदाहरणमादाय इदानीं वयम् अग्रिमां चर्चाम् अनुवर्तयामः। तत्र एवञ्च तद्धितप्रकरणे अस्य प्रथमस्य अवान्तरप्रकरणस्य द्वितीयः पाठः एषः आरब्धः भवति। तत्र वयं सौत्थितिः इति रूपस्य सिद्धिम् आदौ कुर्मः। सु उत्थितः इत्यत्र सूत्थित इति शब्दः आदौ निर्मीयते। नाम शोभनम् उत्थितं यस्य इति कस्मिंश्चित् विग्रहे
सु उत्थित अनयोः मध्ये सवर्णदीर्घसन्धिः भवति सु उत्थित इत्यत्र। सवर्णदीर्घसन्धिना सूत्थित इति शब्दः अत्र सिद्धः भवति। तदनन्तरं सूत्थितस्य अपत्यं पुमान् इत्यस्मिन् अर्थे तद्धितसंज्ञकः इञ इति प्रत्ययः भवति। सूत्थित इञ इञ इति ङित् अतः पठिष्यमाणेन सूत्रेण तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः भवति। नाम सु इत्यत्र सकारोत्तरवर्ती यः उकारः तस्य स्थाने औ इति वृद्धिः भवति। अतः सौ थि त इ भसौन्यत्वात् सौत्थित इत्यत्र तकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। सौत्थित इ मेलनेन सौत्थिति सु सस्यऋत्वे विसर्गे सति इकारान्तस्य शब्दस्य प्रथमाविभक्तेः एकवचने अस्य सौत्थितिः इति रूपं सिद्ध्यति। समीचीनम्। अत्र पश्यन्तु, अस्माभिः सौत्थित इत्यस्मात् शब्दात् प्रत्ययः कृतः। तत्र यदि वयं सूत्थित इत्यत्र आदौ सन्धिकार्यं न कुर्मः, सु उत्थित इत्यवस्थायां सन्धिकार्यं विनैव अथवा सन्धिकार्यनिष्पादनात् पूर्वम् एव केवलात् उत्थित नाम सु उत्थित इति सन्धिकार्यस्य अभावे एव तद्धितसंज्ञकम् इञ प्रत्ययं यदि कुर्मः तर्हि सु उत्थित इञ नाम तद्धितप्रक्रियानन्तरम् अत्र वयं यदि सन्धिकार्यं कुर्मः तर्हि अनिष्टः प्रयोगः लप्स्यते। कथं लप्स्यते तदेकवारं भवन्तः पश्यन्तु, शृण्वन्तु। सु उत्थित इञ, इदानीम् अत्र सु उत्थित अनयोः सवर्णदीर्घः न कृतः वर्तते। आदौ तद्धितप्रक्रियां यदि कुर्मः तर्हि किं भविष्यति इति पश्यन्तु। सु उत्थित इञ इत्यवस्थायाम् इञ अस्ति ङित्, अतः ङित्वात् ततः पूर्वं विद्यमानः यः शब्दः तस्य आदिवृद्धिः स्यात्। इञः पूर्वमत्र कः शब्दः? उत्थित इति शब्दः वर्तते। ततः अपि पूर्वं सु इति वर्तते। इञः इत्यस्मात् पूर्वम् उत्थित इति शब्दः वर्तते इति कृत्वा उत्थित इति शब्दस्य यः आदिः एवं सु उत्थित इत्यत्र इति अर्थात् अनयोः आभ्यां शब्दाभ्यां यद्यपि सन्धिकार्यं कृत्वा तु एकः एव शब्दः अत्र लप्स्यते, परन्तु समासोऽपि विहितः। समासानन्तरं तत्र सु उत्थित आभ्यां शब्दाभ्यां यदि तत्र अस्माभिः इञ इति प्रत्ययः कृतः तर्हि सु इति यः आद्यः अच् वर्तते तस्य आद्यस्य अचः स्थाने वृद्धिः भविष्यति। तर्हि अर्थात् सन्धेः अभावे यदि इञ प्रत्ययं कुर्मः तर्हि का स्थितिः लप्स्यते? सौ उत्थित इञ। समीचीनं। तदनन्तरं वयं सन्धिकार्यं यदि कुर्मः तर्हि इदानीं किं सन्धिकार्यं प्रवर्तते? अत्र वान्तादेशः प्रवर्तते। नाम सौ इत्यत्र विद्यमानः यः औकारः तस्य स्थाने आव इति आदेशः। तथा चेत् का स्थितिः भविष्यति? साव उत्थित इय। उत्थित इत्यत्र तकारोत्तरवर्ती अकारः यः वर्तते तस्य लोपः यस्य इति चैत्यनेन साव उत्थित इ मेलनेन सावुत्थिति सुसस्यरुत्वे विसर्गे सति सावुत्थितिः इति अनिष्टः प्रयोगः लप्स्यते। प्रयोगः तु कः अपेक्षितः?
सौत्थितः इति। अनिष्टः प्रयोगः कः? सावुत्थितः इति। अतः एतादृशः अनिष्टः प्रयोगः न लभ्येत। तदर्थम् अस्य परिनिष्ठितत्वं स्यात् शब्दस्य, यस्मात् शब्दात् अस्माभिः तद्धितप्रत्ययः कर्तव्यः वर्तते। परिनिष्ठितं च परिनिष्ठितं नाम कृतसन्धिकार्यत्वम् इत्युक्तमेव। नाम तद्धितप्रत्ययस्य उत्पत्तेः प्राक् यदि तत्र यस्मात् प्रातिपदिकात् अथवा यस्मात् शब्दात् तत्र तद्धितप्रत्ययः कर्तव्यः, यद्यपि सुबन्तादेव क्रियते परन्तु सुपः लुक् भवति इति जानीमः। यस्मात् तद्धितप्रत्ययः कर्तव्यः तत्र सन्धिकार्यम् आदौ सम्पन्नं भवतु, सन्धिकार्यादिना तत्पदं निष्पन्नम् आदौ भवतु, ततः परमेव तत्र तद्धितप्रत्ययोत्पत्तिः। अतः वयम् आदौ सु उत्थितः अनयोः मध्ये सवर्णदीर्घसन्धिं कुर्याम। सवर्णदीर्घसन्धेः विधानानन्तरं तत्र तद्धितसंज्ञकं प्रत्ययं कुर्मः। इय इति अपत्यार्थकं। ततः परम् अस्माकं तत्र स्पष्टता जायते, अपेक्षितञ्च रूपं लभ्यते। सौत्थितिः सौत्थितिः इति कथं साधितम् इति अस्माभिः दृष्टमेव। एवं खलु? अतः कृतसन्धिकार्यत्वं भवेत् आदौ, ततः परमेव तद्धितप्रत्ययः। कृतसन्धिकार्यत्वं नाम परिनिष्ठितत्वं, परिनिष्ठितत्वं नाम सामर्थ्यं। सामर्थ्यं नाम सामर्थ्यम् इति सूत्रे केन पदेन उक्तं? समर्थानाम् इति, यत्र निर्धारणषष्ठी वर्तते। यतोहि सन्धिविरहे अपि नाम सन्धेः अभावे अपि सामर्थ्यं तु अस्ति एव तत्र। नाम समर्थः पदविधिः इत्यनेन उक्तं सामर्थ्यं तु अत्र अस्ति एव। सन्धेः अभावे अपि सु उत्थित इत्यवस्थायामपि सामर्थ्यं तत्र अस्ति एव, यतः समासात् परं लब्धा सा काचित् स्थितिः वर्तते। एवं किल? अतः एतत् सामर्थ्यं तत्सामर्थ्यात् किञ्चिदिव भिद्यते। नाम अत्र कृतसन्धिकार्यत्वम् आदौ अपेक्षितम्। एवं किल? ततः परमेव तद्धितस्य उत्पत्तिः। अतः सावुत्थितः इत्यादीनि अनिष्टरूपाणि यथा न लभ्येरन् तदर्थम् अत्र समर्थानाम् इत्युक्तम्। एवं खलु? अतः समर्थपदविधिः इति सूत्रगतसामर्थ्यमपि अत्र अपेक्षितमेव, परन्तु इदं सामर्थ्यमपि अत्र अपेक्षितम् इति कृत्वा पुनः समर्थानाम् इति ग्रहणम् अत्र कृतम्। अन्यथा समर्थपदविधिः इत्यनेनैव यत् सामर्थ्यस्वरूपम् अस्माभिः आरम्भात् दृष्टं तत्तु तेनैव सिद्ध्यति स्म। परन्तु एवं रीत्या अपि अत्र काचित् विशिष्टा व्यवस्था तद्धितेषु अवधातव्या। तदर्थम् अत्र अस्माभिः तत्र समर्थानाम् इति पदस्य तत्र प्रयोजनं ज्ञातव्यं भवति। समीचीनम् इति कश्चन विचारः अत्र अस्माभिः समर्थानां प्रथमाद्वा इति सूत्रस्थः कृतः। यद्यपि उदग्रन्थेषु इतोपि एतत् सम्बद्धाः विचाराः प्राप्येरन्, तान् अपि वयं द्रष्टुं शक्नुमः, परन्तु अत्र तावत् व्याख्यातुः अनुसारं नाम परिनिष्ठितत्वं यदुक्तं तस्य इतोपि अथवा ग्रन्थकारस्य अनुसारं सामर्थ्यस्य अत्र यः अर्थः उक्तः तस्य सारल्येन अवगमनाय एकम् उदाहरणमत्र प्रस्तुतं भवतु। इदानीं वयम् अग्रे गच्छामः। अष्टाध्याय्यां साक्षात् अग्रिमं सूत्रं भवति, तत् इत्थम्। प्राग्दीव्यतोण् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति प्राक् इति,
द्वितीयं पदं भवति दीव्यतः इति। तृतीयं च पदं भवति अण इति। प्राक् इति अव्ययं भवति, समीचीनं। दीव्यतः इति पञ्चमी विभक्तेः एकवचनं भवति। अण इति च प्रथमाविभक्तेः एकवचनं भवति। व्याख्याता तु तत्र प्राग्दीव्यतः इत्यत्र अव्ययीभावसमासं कथयिष्यति। तद्वयं व्याख्यातुः दृष्ट्या वयं व्याख्यायामेव द्रक्ष्यामः यत् सः अत्र कथं विग्रहम् अङ्गीकरोति अथवा कथं विग्रहं प्रदर्शयति इति। तत्रैव द्रक्ष्यामः। भवतु। एवं तर्हि तत्र सामान्येन सद्यः बुद्धौ स्थापयन्तु। प्राक् इति अव्ययं भवति, दीव्यतः इति पञ्चमी विभक्तेः एकवचनम्, अण इति तत्र प्रथमान्तं भवति। इदमपि अधिकारसूत्रमेव वर्तते। किं कथयति व्याख्याता पश्यन्तु। तेन दीव्यति खनति जयति जितम् इति एकं सूत्रम् अग्रे पठिष्यते सम्यक्तया। इदानीं पश्यन्तु, तद्धित क्रमः, अष्टाध्यायीक्रमः, सः क्रमः सम्यक् बुद्धौ अवधारणीयः। अतः अष्टाध्यायी भवतां पुरतः भवेत्। एवं किल। अतः अष्टाध्याय्यां तत्र चतुर्थाध्यायस्य प्रथमपादस्य नैव, प्रथमपादस्य नास्ति। तेन दीव्यति खनति जयति जितं चतुर्थाध्यायस्य चतुर्थपादस्य द्वितीयं सूत्रं भवति इदं। किं? प्राग्दीव्यतो क्षन्तव्यः। तेन दीव्यति खनति तेन दीव्यति खनति जयति जितम् इति सूत्रम्। अतः तत्र अवधानं कर्तव्यम्। किं कथयति? तेन दीव्यति खनति जयति जितम् इति चतुर्थाध्यायस्य चतुर्थपादस्य तत्र द्वितीयं यत् सूत्रं भवति, कथयति इति सूत्रस्थदीव्यति शब्द एकदेशस्य अनुकरणमिह दीव्यच्छब्दः। प्राग्दीव्यतः इत्यत्र नाम दीव्यतः प्राक् इत्यत्र दीव्यत् शब्दः यः पठितः सः तत्र प्राग्दीव्य तेन दीव्यति खनति जयति जितम् इत्यस्मिन् सूत्रे यद्दीव्यति इति क्रियापदं पठितं तस्य दीव्यति इति क्रियापदस्य एकदेशस्य अनुकरणम् अत्र वर्तते, दीव्यत् इति। दीव्यति इत्यस्य एकदेशत्वेन दीव्यत् नाम इकारं विहाय अन्यम् अवशिष्टं भागं तत्र एकदेशत्वेन परिगणयितुं शक्नुमः, तद् विवक्षाधीनं। दीव्य इत्यपि एकदेशत्वेन परिगणयितुं शक्नुमः, दी इत्यपि एकदेशत्वेन परिगणयितुं शक्नुमः, तद् एकदेशपरिगणने विवक्षा अस्ति तत्र। अतः तस्य अनुकरणम् इह दीव्यच्छब्दो भवति इत्यर्थः। तेन च तद्घटितं तत्सूत्रं लक्ष्यते इति। नाम तेन नाम यत् अनुकृतं नाम यस्य अनुकरणं कृतं नाम यस्य एकदेशस्य अनुकरणं कृतं तस्मिन् सूत्रे विद्यमानस्य तेन तद्घटितं तत्सूत्रं लक्ष्यते इति। नाम तद् दीव्यति शब्दः यस्मिन् घटितः वर्तते, यस्मिन् वर्तते दीव्यत् इति एकदेशः, यस्य अनुकरणम् इति कृतं तत्सूत्रमेव अत्र लक्ष्यते। नाम तेन दीव्यति खनति जयति जितम् इति सूत्रं तत्र ज्ञातव्यम् अत्र विद्यमानेन दीव्यच्छब्देन। समीचीनं। तर्हि पश्यन्तु, इतः आरभ्य नाम तत्र 83तमं सूत्रं भवति इदं प्रथमे पादे चतुर्थाध्यायस्य। अत्र समग्रः प्रथमः पादः वर्तते, द्वितीयः पादः वर्तते, तृतीयः पादः अपि समग्रः वर्तते। तत्र च द्वितीयं सूत्रं यद् वर्तते ततः पूर्वम् अणधिक्रियते इति अग्रे कथयति। तदाह तेन दीव्यति इत्यतः प्राग्
प्रागणधिक्रियते इति मूले पश्यन्तु। तेन दीव्यति अर्थात् तेन दीव्यति खनति चेति जितम् इति सूत्रात् प्राक् अण् अधिक्रियते, नाम अणः अधिकारः वर्तते इत्यर्थः। समीचीनम्। अग्रे किं कथयति व्याख्याता। तथा च तस्यापत्यम् इत्याद्युत्तरसूत्रेषु केवलम् अर्थनिर्देशपरेषु विधेयप्रत्ययविशेषासंयुक्तेषु किं भवति इत्याकाङ्क्षायाम् अण् इत्युपतिष्ठते इति लभ्यते। अवगम्यते वा? अस्तु, सरलतया पङ्क्तेः अर्थं कथयामि। नाम इतः आरभ्य, कुतः आरभ्य, प्राग् दीव्यतोण् इत्यतः आरभ्य तेन दीव्यति खनति चेति जितम् इति सूत्रात् पूर्वं समीचीनं। यत्र सूत्रैः केवलः अर्थनिर्देशः कृतः वर्तते, परन्तु प्रत्ययः न विहितः वर्तते। यथा तस्यापत्यम् इति, तस्य अपत्यं, तत्र अर्थः उक्तः, परन्तु तस्यापत्यार्थे प्रत्ययः कः भवतु इति चेत् तत्र प्राग्दीव्यतोण् इति अधिकारः तत्र स्वाभाव्येनैव गत्वा उपस्थितः भविष्यति। अण् स्वीकरोतु, अण् इति मया पूर्वमेव अधिकारः कृतः वर्तते, अतः अणं करोतु इति। आम्, यत्र तु तेन दीव्यति खनति चेति जितम् इत्यतः पूर्वम् इतः आरभ्य ततश्च पूर्वं तत्र कस्यचित् प्रत्ययस्य विधानं साक्षात् कृतं वर्तते यदि, यथा अग्रे पठिष्यते दित्यदित्यादित्यपत्युत्तरपदाण्यः, तत्र ण्य इति प्रत्ययः कृतः, तत्र तु एषः अण् न भविष्यति। तत्र विशेषप्रत्ययविधानसामर्थ्यात् अस्य अणः बाधः भविष्यति, तद्वक्ष्यते। परन्तु यत्र सूत्रेण केवलः अर्थः उक्तः वर्तते, नान्यत् किमपि, नाम तत्र प्रत्ययविधानं न कृतं वर्तते, कुतः तेन दीव्यति इत्यतः पूर्वं, तर्हि तत्र अयम् अण् प्रवर्त्स्यति, एतेन अणा तत्र विधानं करिष्यते। अतः एव वसुदेवस्य अपत्यं वासुदेवः इति भवति। समीचीनं। तदेव अस्याः पङ्क्तेः अभिप्रायः। पश्यन्तु किं, तथा च तस्यापत्यम् इत्याद्युत्तरसूत्रेषु, नाम इत्यादीनि यानि अन्यानि सूत्राणि इत्यतः अनन्तरं लप्स्यन्ते केवलम् अर्थनिर्देशपरेषु, नाम केवलं तत्र अर्थस्य एव निर्देशः तैः सूत्रैः कृतः भवति। विधेयप्रत्ययविशेषासंयुक्तेषु, नाम विधेयः यः प्रत्ययः यस्य विधानं कर्तव्यं तादृशप्रत्ययविशेषेण असंयुक्तानि यानि सूत्राणि वर्तन्ते, नाम तेषु सूत्रेषु तत्र प्रत्ययः न संयुक्तः वर्तते, अर्थात् प्रत्ययः यत्र न पठितः वर्तते येषु सूत्रेषु, किं भवति इत्याकाङ्क्षायां, तर्हि तादृश अर्थे गम्यमाने तस्यापत्यम् इति तावदेव उक्तं, प्रत्ययस्तु न उक्तः, तर्हि किं भवति इत्याकाङ्क्षायां, नाम कः प्रत्ययः भवति इत्याकाङ्क्षायाम् अणित्युपतिष्ठते, नाम अण् इति तत्र उपस्थितः भविष्यति इति लभ्यते इति प्राग्दीव्यतोण् इत्यस्य सूत्रस्य अस्माभिः अर्थः ज्ञातव्यः। एवम् अग्रे, नाम तेन दीव्यति खनति चेति जितम् इत्यतः पूर्वं तत्र विभिन्नाः अर्थाः, तस्यापत्यमिति एकम् अर्थम् उक्तं, परन्तु तादृशाः अन्येपि तत्र बहवः अर्थाः लप्स्यन्ते। एवं खलु तेषु च अर्थेषु तत्र प्रत्ययस्य विधानं न कृतं यदि, अर्थविधानं तु तत्र सूत्रैः कृतं, परन्तु प्रत्ययस्य विधानं यदि न कृतं तर्हि अण् तत्र भविष्यति। यत्र तु सूत्रैः अर्थोऽपि उक्तः किञ्च प्रत्ययोऽपि उक्तः, तत्र अण् न भविष्यति, तत्र अस्य अणः बाधो भविष्यति, तद् ज्ञास्यते, अनुपदमेव अग्रे ज्ञास्यते। इमाः सूक्ष्मतया स्पष्टताः कर्तव्याः, अन्यथा अग्रे भ्रमः भवति। यदि इमाः अपेक्षिताः अधिकारादिकं सर्वं पूर्वमेव आधारभूताः इमाः अपेक्षिताः व्यवस्थाः अवगताः यदि, तर्हि निश्चयेन तत्र सरलतया अग्रे बोधो भवति,
दृढतया च सः बोधः बुद्धौ तिष्ठति। अस्तु, अग्रे कस्मात् भवति इत्याकाङ्क्षायां समर्थात् प्रथमात् इति प्रकृतिविशेषः लभ्यते। एवं खलु, नाम अयम् अण् कस्मात् भवति इति चेत् तदेव समर्थानां प्रथमाद् वा इति पठितमेव खलु। नाम तत्र समर्थेषु, नाम तत्र पदेषु समर्थेषु यः प्रथमः वर्तते तस्मात् भवति। प्रथमत्वं च कथं ज्ञातव्यम् इति वयं जानीमः। नाम तस्यापत्यम् इत्यादिषु सूत्रेषु यत् प्रथमतया सूत्रम् उच्चारितं भवति एवं खलु, तदपि कुतः पूर्वं पूर्वं प्राग्दिशो विभक्तिः इत्यतः पूर्वं पूर्वम् इत्यपि बुद्धिः कर्तव्या। अतः तस्मादेव तत्र नाम प्रथमान्तनिर्दिष्टः यः शब्दः अथवा प्रथमान्तनिर्दिष्टं यत् प्रातिपदिकं यत् पदं तत्र विग्रहे, क्षन्तव्य प्रथमान्त्यदि न, प्रथमपदेन नाम सूत्रे विद्यमानेन प्रथमपदेन तद्धितस्य विग्रहे यस्य निर्देशः कृतः सः षष्ट्यन्तो वा प्रथमान्तो वा तृतीयान्तो वा यः कोऽपि वा, तस्मादेव तत्र अण् भविष्यति इत्यर्थः। समीचीनम्। कथयति अग्रे, यत्र तु विधेयः प्रत्ययविशेषः श्रूयते एवं खलु, तत्र अण् इति नोपतिष्ठते इति तदुक्तमेव। यथा तत्र दित्यदित्यादित्य इत्यादिना सूत्रेण अण्य इति प्रत्ययः क्रियते। अतः तादृशस्थानेषु विधेयः यः प्रत्ययविशेषः वर्तते, नाम यस्य विधानं कर्तव्यं वर्तते, सः यदि श्रूयमाणः वर्तते साक्षात्, तत्र तु अण् इति नोपतिष्ठते। कथयति, अण् इत्यस्य औत्सर्गिकतया वैशेषिकेण इयादिना बाधात् इति। अतः अग्रे अत इय इति वक्ष्यते अथवा अयम् अण्य इत्येव वक्ष्यते। तर्हि तत्र तु प्रत्ययविशेषः उक्तः, अतः अस्य औत्सर्गिकस्य, उत्सर्गशास्त्रं नाम सामान्यशास्त्रं, विशेषशास्त्रं नाम तस्य बाधकं शास्त्रम्। अतः अण् इत्यस्य औत्सर्गिकतया नाम सामान्यतया प्रवृत्तस्य वैशेषिकेण विशेषशास्त्रं यद् वर्तते नाम अपवादत्वेन इयादिना बाधात्, नाम इय प्रत्ययादिभिः अस्य अणः बाधः तत्र तत्र करिष्यते यत्र यत्र साक्षात् प्रत्ययविधानम् उक्तं वर्तते इत्यर्थः। समीचीनम्। इति अयं विशेषः भवति तत्र प्राग्दीव्यतोण् इत्यस्मिन् सूत्रे। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। साक्षात् अष्टाध्याय्याम् अपि अग्रिमं सूत्रं भवति अश्वपत्यादिभ्यश्च इति। अश्वपत्यादिभ्यः इति प्रथमाविभक्तेः क्षन्तव्यः पञ्चमी विभक्तेः बहुवचनान्तः प्रयोगः भवति। च इति तत्र अव्ययपदं भवति। अश्वपतिः आदिः येषां ते अश्वपत्यादयः तेभ्यः अश्वपत्यादिभ्यः इति। अश्वपत्यादिः कश्चन गणः पठितः सूत्रकारेण, तस्य गणस्य पाठमेव आदौ कुर्मः, तदनन्तरं सूत्रार्थः अथवा अत्र पदानाम् अनुवृत्त्यादिकं सर्वं विचारयामः। अश्वपत्यादिगणः एवं भवति। कथम्? अश्वपति, ज्ञानपति, शतपति, धनपति, गणपति, स्थानपति, यज्ञपति, राष्ट्रपति, कुलपति, गृहपति, पशुपति, धान्यपति, धन्वपति, बन्धुपति, धर्मपति, सभापति, प्राणपति, क्षेत्रपति इति इत्यश्वपत्यादयः अथवा इति अश्वपत्यादिगणः। एवं रीत्या तत्र गणपाठे एते शब्दाः दृश्यन्ते अश्वपत्यादिगणे भवतु। कथयति चकारात् प्राग्दीव्यतोण् इत्यनुकृष्यते, नाम प्राग्दीव्यतोण् इति समग्रमपि सूत्रमत्र अनुवर्तते। समीचीनम्।
तद्धिताः इति अधिकारः अस्ति एव। ज्ञाप्रातिपदिकात् इति प्रत्ययः परश्च एते सर्वेपि अत्र अनुवर्तन्ते। यतः तत्र उक्तं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च नाम आपञ्चमपरिसमाप्तेः अधिकारत्रयं तदस्माभिः तत्र दृष्टमासीत्। समीचीनम्। अतः तदधिकारत्रयस्य कस्य ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अधिकारत्रयस्य समग्रे अपि तद्धितप्रकरणे अग्रे प्रवृत्तिः ज्ञेया। क्वचित् इतस्ततः भविष्यति तत्रैव द्रक्ष्यते। नाम क्वचित् कश्चन प्रत्ययः परतः एव न भविष्यति, पूर्वं प्रातिपदिकात् पूर्वमपि भविष्यति, तदग्रे ज्ञास्यामः। बहुच विभाषा पुरस्तात्तु इत्यादिषु तत्र ते विशेषविधयः तत्र तत्रैव स्फुटाः भविष्यन्ति। सामान्येन तु सर्वत्रापि प्रातिपदिकात् ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वत्रापि उपस्थास्यते एव। अस्तु। तदाह किमाह एभ्यः अण् स्यात् प्राग्दीव्यतीयेषु अर्थेषु इति। आम्, गतसूत्रे प्राग्दीव्यतोण तत्र अव्ययीभावः नास्ति, अत्र अव्ययीभावचर्चां कथयिष्यति। नाम अस्य सूत्रस्य अर्थे कथयिष्यति। कस्य सूत्रस्य अर्थे? अश्वपत्यादिभ्यश्च इत्यत्र तस्य भिन्नं प्रयोजनमपि द्रक्ष्यते। गतसूत्रे तु भिन्नं भिन्नं पदत्रयमेव वर्तते। प्राग् इति भिन्नं, दीव्यतः इति भिन्नम्, अण् इति च भिन्नम्। अस्तु। ततः अग्रे कथयति। सूत्रार्थः कः दृष्टः? एभ्यः अण् स्यात् प्राग्दीव्यतीयेषु अर्थेषु। नाम अश्वपत्यादिगणपठिताः ये शब्दाः तेभ्यः अण् इति प्रत्ययः भवति प्राग्दीव्यतीयेषु अर्थेषु गम्यमानेषु। नाम तदेव इतः आरभ्य तेन दीव्यति खनति चेति चितम् इत्यतः पूर्वं तत्र बहवः अर्थाः उक्ताः वर्तन्ते। यथा तत्र अपत्यार्थः वर्तते, गोत्रापत्यार्थः वर्तते, युवापत्यार्थः, तदनन्तरं सास्य देवता, तस्य समूहः, तदधीते तद्वेद, तत्र जातः, प्रायभवः, सम्भूतः, उक्तः, तत्र भवः, तस्य व्याख्यानः, ततः आगतः, प्रभवति, सोऽस्य निवासः, अभिजनः, भक्तिः, तेन प्रोक्तं, तस्य इदं, तस्य विकारः, तस्य अवयवः इत्यादयः तत्र बहवः अर्थाः तत्र तेन दीव्यति खनति जयति जितम् इत्यतः पूर्वम् उक्ताः वर्तन्ते। समीचीनम्। अतः अश्वपत्यादिगणे पठिताः ये शब्दाः वर्तन्ते तेभ्यः तत्र अण् इति प्रत्ययः भवति। तत्र अर्थास्तु बहवः भवितुम् अर्हन्ति ये अधुनैव मया परिगणिताः। अतः ते च क्रमशः अग्रे अग्रे यथा अस्माभिः पठिष्यते तथा तेषाम् अर्थानां परिचयः भविष्यत्येव। सद्यः सामान्येन ते अर्थाः के भवितुम् अर्हन्ति इति मया सामान्येन कतिपये अर्थाः अत्र पठिताः। समीचीनम्। तर्हि अर्थः भिद्येत परन्तु प्रत्ययः तु समानः एव भविष्यति। प्रत्ययः तु अण् एव भविष्यति केभ्यः? अश्वपत्यादिगणे पठितेभ्यः शब्देभ्यः। समीचीनम्। अस्तु, व्याख्यानं प्रति आगच्छन्तु। दीव्यतः प्राग्दीव्यत् इति अपपरिबहिरञ्चवः पञ्चम्या इत्यव्ययीभावः इति। तेन अत्र अव्ययीभावसमासः कृतः वर्तते। एवं खलु तत्र अपपरिबहिरञ्चवः पञ्चम्याः इति च सूत्रम् अस्माभिः अव्ययीभावसमासप्रकरणे पठितमेव। एवं किल? तत्र तदेव अपपरिबहिरञ्चवः नाम अञ्चूत्रपदं यद्वर्तते तच्च समस्यते केन? पञ्चम्यन्तेन सह समस्यते, स च अव्ययीभावः भवति इति अस्माभिः तत्र पठितम्। अक्षपरि
शलाका इत्यादीनि उदाहरणानि तत्र दृष्टानि। तत्र प्राग्वनं प्रत्यग्वनम् इत्यादीनि च उदाहरणानि अस्माभिः दृष्टानि आसन्, भवन्तः स्मरेयुः। अतः तेन एव अत्र अव्ययीभावसमासः। अत्र अव्ययं किं वर्तते? प्राक् इति। अञ्चूत्रपदत्वं तस्य वर्तते। यतः प्र उपसर्गपूर्वकात् अञ्चु इति धातोः प्राक् इति सिद्ध्यति। अस्यापि रूपसिद्धिः विषये अस्माभिः अपपरिबहिरञ्जवः इत्यत्र चर्चा कृता आसीत्। एवं खलु? तर्हि विग्रहः कथं? दिव्यतः प्राक्, प्राक् दीव्यत् इति अव्ययीभावसमासः उक्तः। अपपरिबहिरञ्जवः पञ्चम्या इत्यव्ययीभावः। तर्हि कुत्र कस्मिन् विषये इदमुच्यमानं वर्तते? तत्र सूत्रार्थः यः कृतः, एभ्यः अणस्यात् प्राग्दीव्यतीयेषु इति। नाम प्राग्दीव्यतीयेषु इति रूपं साधनीयं वर्तते। तस्य रूपस्य साधनाय प्रक्रिया उच्यमाना वर्तते आरम्भात्। दीव्यतीयेषु इति सूत्रार्थकरणसमये ग्रन्थकारेण यदुक्तं तस्य रूपसिद्धिविषये अत्र चर्चा। अस्तु, तर्हि प्राग्दीव्यते इत्यत्र अव्ययीभावः। तदनन्तरं कथयति झयः इति टच् तु न। नाम झयः इत्यनेन सूत्रेण अत्र टच् इति प्रत्ययः न भवति। कुतः? तस्य पाक्षिकत्वात्। नाम विकल्पेन भवति, एकत्र भवति, अपरत्र न भवति। अतः यत्र न भवति तत्र प्राग्दीव्यत् इत्येव चिन्तयन्तु इति। तदनन्तरं कथयति प्राग्दीव्यतो भवाः प्राग्दीव्यतीयाः इति। एवं किल? प्राग्दीव्यतः भवाः, दिव्यतः प्राग् ये जाताः भवन्ति ते प्राग्दीव्यतीयाः भवन्ति। भवार्थे प्रकृते छप् प्रत्ययः कृतः इत्यर्थः। कः तद्धित प्रत्ययः? अग्रे वक्ष्यते। वदन्नेव अस्ति किं? वृद्धाच्छः। यथा प्राग्दीव्यत् इत्यस्य वृद्धसंज्ञा वर्तते। केन? वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यनेन। अतः प्रकृते छप् प्रत्ययः भवति। अतः प्राग्दीव्यत् ई, छस्थाने ईय इति आदेशः भवति। छकारोत्तरवर्ति अकारस्तु तथैव तिष्ठति। ई इति न ईय इति। प्राग्दीव्यत् ईय अ मेलनेन प्राग्दीव्यतीय तेषु प्राग्दीव्यतीयेषु इति उपरि व्याख्यायां यः प्रयुक्तः प्रयोगः सः साधितः एवं युक्त्या। ते के? ते अर्थाः। अतः तेषु अर्थेषु प्राग्दीव्यतीयेषु अर्थेषु समीचीनं कथयति। अत्र नाम अग्रे शङ्क्यते। नाम प्राग्दीव्यत् इति अव्ययं खलु सम्पन्नम्, समासनिष्पन्नं पदम् अव्ययत्वं खलु भजते। अतः कथमत्र छप् प्रत्ययः उक्तः? यतः अव्ययात् तु कश्चन विशिष्टः प्रत्ययः पृथगेव खलु उक्तः वर्तते। कः सः? त्यप्। अव्ययात्यप्। तर्हि त्यपा खलु भाव्यं। कथं छप् प्रत्ययः कृतः? तद् कथयति अग्रे। अव्ययात्यप् इति तु न अव्ययीभावस्य अव्ययत्वे इति तु न। एतदनन्तरम् अर्धविरामं स्थापयन्तु, अन्यथा भ्रमः भवति। अव्ययात्यप् इति तु न। कुतः न इति चेत् अव्ययीभावस्य अव्ययत्वे, नाम अव्ययीभावस्य अव्ययत्वम् उच्यते इति कृत्वा तत्र नाम अव्ययत्वे सति लुङ् मुखस्वरोपचारः प्रयोजनम् इति परिगणनात्। नाम तत्र भाष्यादिषु परिगणनं कृतं वर्तते। नाम अव्ययीभावस्य किं प्रयोजनं वर्तते, तस्य प्रयोजनानां परिगणनं कृतं वर्तते। किं नाम लुक् इति प्रयोजनं भवति, मुखस्वरोपचारः इति च प्रयोजनं भवति। लुक् तु अस्माभिः अव्ययीभावसमासप्रकरणे पठितमपि, अधिहरित्यादीनि रूपाणि साधितानि। मुखस्वरोपचारविषयः कदाचित् अग्रे आगच्छेत्, तदा पठ्येत। स्वरविषयः सः इति कृत्वा कदाचित् स्वरप्रकरणे अस्य चर्चा स्यात्। नाम इमानि एव प्रयोजनानि वर्तन्ते। कस्य? अव्ययीभावस्य। अतः तत्र त्यपा एव भाव्यं, छप् प्रत्ययेन भवितुं न शक्येत इति वक्तुं न शक्नुमः।
यतः अव्ययीभावस्य प्रयोजनेषु साक्षात् तत्र परिगणनं कृतं वर्तते, लुक् वर्तते, मुखस्वरोपचारश्च वर्तते इति। एवं किल। अतः तत्र त्यप् तु न भवति, नाम त्यप् तस्य प्रयोजनेषु न परिगणितम् इति। अतः तत्र अस्मात् छप् प्रत्ययः अर्हति भवितुम् इत्युच्यते। यद्यपि छप् प्रत्ययः अपि तत्र न प्रयुक्तः, तत्र प्रयोजनेषु न परिगणितः, परन्तु विशेषेण तत्र अव्ययात् यः त्यप् इति उच्यमानः वर्तते खलु, सः प्रकृते न भवति। अव्ययात्यप् इति प्रकृते कुतः न भवति, नाम तत्र तदेव, नाम अस्य प्रयोजनानि पृथक्तया परिगणितानि वर्तन्ते, तत्र त्यप् न परिगणितः, अतः त्यप् न भवति खलु। छप् प्रत्ययश्च यः वर्तते सः अव्ययादेव विहितः इति नास्ति, एवं खलु। अत्र एषा बुद्धिः किञ्चित् सूक्ष्मतया कर्तव्या, अन्यथा भ्रमः जायेत सिद्धान्ते। छप् प्रत्ययः यः विहितः सः तु अव्ययादेव भवतु इति नास्ति खलु, सः तु सामान्येभ्यः सर्वेभ्यः शब्देभ्यः अपि यत्र यत्र तस्य योग्यता वर्तते तत्र तत्र सर्वेभ्यः अपि शब्देभ्यः तस्य प्रवृत्तिः भवितुम् अर्हति। त्यप् तु विशेषेण अव्ययादेव विहितः, परन्तु अव्ययं यदि इदम् अव्ययीभावसमासः यदि अव्ययत्वं, तर्हि तस्य तु प्रयोजनानि परिगणितानि वर्तन्ते, लुक् मुखस्वरोपचाराः च। त्यप् तेषु प्रयोजनेषु न परिगणितः इति कृत्वा त्यपः विधानं न भवति इति अग्रे कथयति। अत एव अव्ययानां भमात्रे टिलोपः इत्यपि न भवति इति। तत्रापि विशेषेण अव्ययानां कृते एव उक्तं, नाम भमात्रे सति टिलोपः भवति, तर्हि तदेव प्रकृते प्राग्दीव्यत् ईय इत्यत्र भसंज्ञा भवति, प्राग्दीव्यत् इति अव्ययीभावनिष्पन्नस्य अव्ययस्य, तर्हि टिलोपः स्यात् खलु, केन अव्ययानां भमात्रे टिलोपः इति कृत्वा न, टिलोपः यदि स्यात् तर्हि अत् ततः लुप्येत, किम् अवशिष्येत, प्राग्दीव्य इति अवशिष्येत, तदनन्तरं प्राग्दीव्य ईय, प्राग्दीव्यीय इति अनिष्टः प्रयोगः स्यात्। अतः परिगणनात्, नाम भाष्यादिषु लुङ्मुखस्वरोपचाराः प्रयोजनम् अव्ययीभावस्य इति प्रयोजनानां परिगणनात् तत्र अव्ययानां भमात्रे टिलोपः इत्यपि तत्र न भवति। कुतः? यतः साक्षात् तत्र परिगणनं कृतमेव वर्तते, तस्मिंश्च परिगणने अव्ययानां भमात्रे टिलोपः इति नान्तर्भवति, न च त्यप् तत्र अन्तर्भवति, एवं खलु। अतः अतः तत्र प्राग्दीव्यतीयेषु इति प्रयोगः साधुः प्रयुक्तः, तस्मिन् प्रयोगे नास्ति आपत्तिः, ग्रन्थकारेण सः प्रयोगः यः कृतः सः प्रयोगः दुष्टः न, साध्वेव इति तस्य साधुत्वप्रतिपादनाय व्याख्यात्रा अत्र प्रयत्नः कृतः, तावदेव। तच्च अस्माभिः ज्ञातव्यः। किञ्च अयं प्रयोगः एतेन एव कृतः इति नास्ति, वृत्त्यादिषु अपि दृश्यते, प्राग्दीव्यतीयेषु अणप्रत्ययः भवति इति तत्रापि अयं प्रयोगः अस्मात् प्राक्तनाचार्यैरपि अयं प्रयोगः विचिन्त्य एव कृतः वर्तते। नाम एषा व्यवस्था या व्याख्यात्रा अस्माकं पुरतः अस्य प्रयोगस्य साधुत्वसम्पादनाय या उक्ता, सा व्यवस्था प्राक्तनैः आचार्यैः अपि चिन्तिता वर्तते। अतः एव तादृशस्य प्रयोगस्य तत्र दर्शनं भवतु। अग्रे कथयति, ननु प्राग्दीव्यतोण् इत्येव सिद्धे किमर्थम् इदं सूत्रम्? एवं वा न वा? प्राग्दीव्यतोण् इति किमुक्तं? तेन दीव्यति इत्यतः प्राग् अण् अधिक्रियते, समीचीनम्। तर्हि अश्वपत्यादयः शब्दाः पार्थक्येन पठनीयाः इति का अपेक्षा? शब्दस्तु सिद्धः वर्तते आदौ एव, शब्दं स्वीकृत्य ततः अणं कुर्मः, वा न वा? शब्दानां निर्देशः नाम तत्तच्छब्दस्य निर्देशः सूत्रेण कर्तव्यः एव इति नास्ति खलु। कश्चन शब्दः अस्ति, सः अष्टाध्याय्यां नापि पठितः, अस्मिन् अधिकारे नापि पठितः,
प्रत्ययस्तु उक्तः वर्तते खलु, अतः प्रत्ययविधानं तस्मात् भवितुम् अर्हति। अतः प्राग्दिव्यतोण इत्यनेनैव अश्वपत्यादिभ्यः शब्देभ्यः अण् सम्भवति खलु। किमर्थं पृथक्तया तत्र अश्वपत्यादिभ्यश्च इति पृथक् सूत्रम् अत्र आरब्धं। गणश्च कृतः, अश्वपत्यादिगणे केचन शब्दाः पठिताः, तेभ्यः अण् भवतु इति कुतः? अर्थनिर्देशस्तु न कृतः एतेन। विशेषेण अर्थनिर्देशस्तु न कृतः, क्रियमाणः वर्तते। अर्थनिर्देशः अपि अनुवृत्त्या एव अत्र स्वीक्रियमाणः वर्तते खलु। एभ्यः अण् स्यात् प्राग्दीव्यतीयेषु अर्थेषु। समीचीनं। तदेव कथयन्नस्ति व्याख्याता। किम् उक्तवान्? ननु प्राग्दीव्यतोण् इत्येव सिद्धे किमर्थमिदं सूत्रम् इत्यत आह। नाम प्रयोजनं कथयति। किं कथयति? वक्ष्यमाणस्य इति वक्ष्यमाणस्य ण्यस्यापवादः इति कथयति। दित्यदित्यादित्यपत्युत्तरपदाण्यः इति वक्ष्यमाणस्य पत्युत्तरपदत्वप्रयुक्तण्यप्रत्ययस्य वाधनार्थम् इत्यर्थः इति सूत्रं पठिष्यते। अचिरेण एव पठिष्यते, अस्मिन् प्रकरणे एव पठिष्यते। अष्टाध्याय्याम् अश्वपत्यादिभ्यश्च इत्यतः साक्षात् अग्रिममेव सूत्रं किं? दिति अदिति आदित्य पत्युत्तरपदात् ण्यः। नाम तादृशं पदं यस्य पदस्य अन्ते पति इति शब्दः भवति, तस्मात् ण्यप्रत्ययः भवति। एवं वा न वा? अश्वपत्यादिगणे सर्वेपि शब्दाः पत्यन्ताः एव, परन्तु अखिलेषु अपि पत्यन्तेषु कतिपये पत्यन्ताः शब्दाः तादृशाः सन्ति येभ्यः अपत्यादिषु अर्थेषु, नाम प्राग्दीव्यतीयेषु अर्थेषु ण्यप्रत्ययः नेष्टः। कुतः? अनिष्टं रूपं भवति। अतः अणप्रत्ययः एव अपेक्षितः। अतः सूत्रकारः महत्या सूक्ष्मेक्षिकया सर्वान् अपि पत्यन्तान् शब्दान् पत्यन्तानि सर्वाणि अपि पदानि दृष्टवान्। तेषु सः क्वचित् ण्यप्रत्ययम् अन्ते पश्यति, क्वचित् अण् प्रत्ययं पश्यति, अथवा क्वचित् आश्वपतम् इति अन्ते पश्यति, क्वचित् प्राजापत्यम् इत्यादि पदं पश्यति। प्राजापत्यं सः पश्यति, ओहो अत्रापि पतिशब्दः एव अस्ति, परन्तु प्रत्ययभेदः। आश्वपतम् इत्यत्रापि पतिशब्दः अन्ते वर्तते, तथापि तत्र प्रत्ययभेदः। यद्यपि प्रत्ययस्तु तेन स्वयं कल्पितः, परन्तु रूपे भेदः वर्तते। पत्यन्तेषु सर्वत्रापि रूपे भेदः वर्तते। अतः रूपभेदस्य अन्वाख्यानव्यवस्थायै तत्र येभ्यः ण्यन्तता न श्रूयमाणा वर्तते तान् शब्दान् सः पृथक् कृतवान्, गणमेव कृतवान्। अतः उक्तवान् च, नाम एभ्यः शब्देभ्यः तत्र ण्यप्रत्ययः न भवतु, ण्यप्रत्ययस्य बाधः अत्र अणा भवतु, एतदर्थं तेन पृथक्तया सूत्रमेव आरब्धं। किम्? अश्वपत्यादिभ्यश्च गणश्च कृतः। तत्र पत्यन्ताः केचन शब्दाः पठिताः, तेभ्यः तत्र अण एव तत्र तेन विहितः। अतः प्राप्तस्य ण्यस्य बाधः यथा स्यात् तदर्थम् अत्र प्रकृते नाम इदं सूत्रम् आरब्धम् इत्यर्थः। तदेव पुनः व्याख्यातुः पङ्क्तिं पश्यन्ति यदि अवगमनं पूर्णतया भवति। किमुक्तं? दित्यदित्यादित्यपत्युत्तरपदाण्यः इति वक्ष्यमाणस्य पत्युत्तरपदत्वप्रयुक्तण्यप्रत्ययस्य बाधनार्थम् इत्यर्थः। समीचीनम् इति एतावान् विशेषः अस्य सूत्रस्य वर्तते। समीचीनम्। अस्य उदाहरणानि साधयिष्यन्ते, परन्तु तत्र उदाहरणानां साधनाय तत्र सूत्रम् एकम् अपेक्षितं वर्तते, आदिवृद्धिविधायकं सूत्रं। तत् सूत्रम् अत्र चर्च्यमानं वर्तते आदौ। समीचीनम्
अस्तु एवञ्च तद्धितानाम् उदाहरणानाम् अपि आरम्भं तत्र ईश्वरस्य नाम्ना कुर्वन् अस्ति। बहु चतुरः ग्रन्थकारः नाम तद्धितप्रकरणमपि इदं यद्यपि एतद् व्याख्यासु न उक्तं परन्तु मया उच्यते तद्धितप्रकरणमपि निर्विघ्नम् इदं समाप्तं भवतु इति। अतः गणपतिः इति ईश्वरस्य वैदिकं नाम भवति। गणानां त्वा गणपतिं हवामहे इत्यादिषु मन्त्रेषु। पौराणिकवाङ्मये च शिवपार्वत्योः पुत्रविशेषः गजमुखः। अतः पौराणिकैरपि माङ्गल्यार्थं तस्य निर्विघ्नतया स्मरणं क्रियते। वैदिकैस्तु सर्वव्यापकः परमपिता परमात्मा परमेश्वरः यः वर्तते गणपतिः नाम्ना वेदे सङ्कीर्तितः तस्य विभोः स्मरणं क्रियते भवतु नाम। एवञ्च गणपतिशब्दः तत्र अश्वपत्यादिगणे पठितः इति कृत्वा गणपतेः अपत्यं पुमान् गाणपतः अथवा गणपतेः अपत्यं गाणपतम् इति अपत्यम् अस्तु। अपत्यम् इत्यस्य एव विशेषणत्वेन स्वीकर्तव्यम् इति गाणपतम् इति अपि भवितुम् अर्हेत्। परन्तु पुमान् यदि सः तर्हि तु गाणपतः इत्येव खलु वक्तव्यं वा न वा? भवतु तर्हि तस्य गाणपतम् इति रूपे आदिवृद्धेः अपेक्षा भविष्यति इति कृत्वा तत्र अस्माभिः तत्सूत्रम् आदौ अत्र पठ्यमानं वर्तते। समीचीनम्। अतः तदर्थम् इदानीं गन्तव्यं क्व? सप्तमाध्यायः वर्तते, द्वितीयः पादः वर्तते। समीचीनं। तत्र च अन्ते सप्तमाध्यायस्य द्वितीयपादस्य अन्ते प्रवेष्टव्यं। तत्र पश्यन्तु सूत्रक्रमः कथं वर्तते तत् पश्यन्तु। तत्र एवं सूत्राणि पठितानि। यः सौ इदो पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचोण्यणिति अतोपधायाः। मृजेर्वृद्धिः इत्यतः अवधानं कुर्वन्तु। 14,100तमं सूत्रं। मृजेर्वृद्धिः अचोण्यणिति अतोपधायाः तद्धितेष्वचामादेः किति च। एषु सूत्रद्वयम् अत्र पठिष्यते। तद्धितेष्वचामादेः किति च इति च। अस्तु, किति च इति च अर्थात् किति इति सूत्रं च इति मम अभिप्रायः। अस्तु। व्याख्याता सूत्रारम्भं करोति साक्षात्। अस्तु। सूत्रं तद्धितेष्वचामादेः इति पदच्छेदः द्रष्टव्यः। तद्धितेषु सप्तमी विभक्तेः बहुवचनं भवति। कस्य शब्दस्य? तद्धित इति शब्दस्य। अचाम् इति षष्ठ्यन्तं पदं भवति। अच् इति हलन्तस्य। आदेः इति षष्ठीविभक्तेः एकवचनं भवति। अचाम् इति अवयवषष्ठी, आदेः इति स्थानषष्ठी। अस्तु। किं कथे व्याख्याता अचोण्यणिति इति अनुवर्तते। अधुनैव अष्टाध्यायीक्रमः दृष्टः। अचोण्यणिति इति समग्रमपि अनुवर्तते। मृजेर्वृद्धिः इत्यतः वृद्धिः इति च नाम ततः वृद्धिः इति अनुवर्तते। अचामिति अवयवषष्ठी न निर्धारणषष्ठी इति। अस्तु। अचामिति निर्धारणषष्ठी नाम अचः ये वर्तन्ते तेषु इति अर्थः। तदाह ङीतीति मूले सूत्रार्थः द्रष्टव्यः। किं कथयति पश्यन्तु। ङितिणिति च तद्धिते परे नाम तादृशतद्धितसंज्ञकः प्रत्ययः यः तद्धितसंज्ञकः यः प्रत्ययः णित् भवतु। ण इति यस्य सः णित्, ञ इति यस्य सः ञित्। तच्च कुतः आयातम्? अचोण्यणिति इत्यतः आयातम्। तद्धिते परे नाम ङितिणिति च तद्धिते परे। एवं खलु। अचाम् आदेः
अचः नाम अचवर्णः ये नाम तत् तत् शब्दे यावन्तः अचः वर्तन्ते तेषु यः आद्यः अच् वर्तते तस्य आदेः अचः वृद्धिः स्यात् एवं खलु इति एतेन सूत्रेण उच्यते। समीचीनम्। अस्तु, एतावता वृद्धिविधायकमेकं सूत्रम् उक्त्वा तदनन्तरम् अपरं सूत्रं कथयति किं कीति च इति। एवं खलु अन्तिमं सूत्रं भवति सप्तमाध्यायस्य द्वितीयपादस्य, अधुनैव अस्माभिः दृष्टम्। अतः तदपि अत्र उच्यते किति। सप्तमी विभक्तेः एकवचनं वर्तते, च इति अव्ययपदं वर्तते, क इति यस्य सः कित्, तस्मिन् किति। तथेति किमुक्तं मूले किति तद्धिते च तथा नाम अचाम् आदेः अचः वृद्धिः इत्यर्थः। तथा नाम यथा गतसूत्रे उक्तं तथा नाम किति प्रत्यये परतः अपि अचां यः आदिः अच् तस्य अचः वृद्धिः भवति इत्यर्थः। कथयति अग्रे व्याख्याता। इदं सूत्रं प्रकृतानुपयुक्तमपि नाम प्रकृते अनुपयुक्तमपि नाम प्रकृते यः प्रसङ्गः अस्माकं प्रचलति तत्र अस्य अपेक्षा नास्ति, तथापि प्रकृते अनुपयुक्तमपि व्याख्यासौकर्यात् इहोपन्यस्तम् इति। व्याख्यासौकर्यात् अनुवृत्त्यादिसौकर्याच्च अत्रैव अस्य उपन्यासः कृतः। अत्र ग्रन्थकारोऽपि स्वतन्त्रः वर्तते। यदि व्याख्यासौकर्यमेव पश्यामः तर्हि अन्यत्रापि व्याख्यासौकर्यार्थं पाणिनीयक्रमः एव खलु आश्रयणीयः, परन्तु तथा न। अन्यत्र तु प्रक्रियाक्रमः एव आश्रितः। क्वचित् यत्र पश्यति तत्र अस्तु अत्रैव व्याख्यानं करोमि अस्य सूत्रस्य, यदा प्रयोजनं भविष्यति तदा एतत् सूत्रं स्वयमेव तत्र स्मृतम् अथवा चर्चितं भविष्यति अध्येतृभिः। अतः ग्रन्थकारः अत्र स्वतन्त्रः। अस्तु, तर्हि तदाह जातं किति च इत्यस्य विवरणं जातम्। अग्रे कथयति मूले अश्वपतेरपत्यादि आश्वपदम् एवं खलु आदिना समूहाद्यर्थसङ्ग्रहः नाम पश्यन्तु तत्र आश्वपदमिति यद् उदाहरणं दत्तं मूले तस्य अश्वपतेः अपत्यम् एतावदेव तत्र नोक्तं। किमुक्तम्? अश्वपतेः अपत्यादि इति उक्तं। यतः तेन दीव्यति खनति जयति जितम् इत्यतः पूर्वं ये अर्थाः पठिताः तेषु अर्थेषु अश्वपति इति शब्दात् अणप्रत्ययः भवति। तत्र च अपत्यार्थः केवलः एकः एव अस्ति इति नास्ति। एवं वा न वा? तत्र तु समूहादयः अन्येपि अर्थाः वर्तन्ते ये अस्माभिः परिगणिताः एव। रिक्ते काले भवन्तः अष्टाध्याय्याः पारायणं कुर्वन्तु। पारायणसमये तत्र के अर्थाः तेन दीव्यति इत्यतः पूर्वम् आयान्ति तदा काचित् स्पष्टा कल्पना भवति, यद्यपि अग्रे अग्रे भविष्यति। एवं किल आदिना समूहाद्यर्थसङ्ग्रहः नाम समूहादयः नाम अश्वपतीनां समूहः अथवा अश्वपतेः समूहः इत्यादि विग्रहे अपि आश्वपतमिति रूपं भवति। अश्वपतेः अपत्यम् इत्यस्मिन् अर्थे अपि तत्र आश्वपतमिति रूपं भवत्येव। अश्वपतेः निवासः आश्वपतं यतः सोऽस्य निवासः इत्यपि तत्र अर्थः वर्तते। अश्वपतिना प्रोक्तम् आश्वपतं यतः सोऽपि तत्र अर्थः प्राग्दीव्यति येषु अन्तर्भवति इत्यर्थः। समीचीनम्। अतः आदिशब्दस्य तत्र पाठः कृतः इत्यर्थः। अस्तु, इतः अग्रे आश्वपतम् इत्यस्य रूपस्य सिद्धिं श्वः वयं करिष्यामः। अन्ये च अत्र सैद्धान्तिकाः विचाराः ये उक्ताः वर्तन्ते तांश्च विचारान् वयं पठिष्यामः। सद्यः तावत् अत्रैव विरामं कुर्मः। अत्रैव तत्र वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
एवञ्च तद्धितप्रकरणस्य अस्य द्वितीयः पाठः तद्धितेष्वपि अथापत्याधिकारविकारान्तार्थसाधारणप्रत्ययाः इति आद्यस्य प्रकरणस्य द्वितीयः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।